श्रीवाराही अष्टोत्तरशतनामावळी श्रीवराहवदनाय नमः श्रीवाराह्ये नमः श्रीवररूपिण्ये नमः श्रीक्रोडाननाय नमः श्रीकोलमुख्यै नमः श्रीजगदम्बायै नमः श्रीतारुण्ये नमः श्रीविश्वेश्वर्ये नमः श्री शङ्खिण्ये नमः श्रीचक्रिण्ये नमः श्रीखड्गशूलगदाहस्ताय नमः श्रीमुसलधारिण्यै नमः श्रीहलसकादिसमायुक्तायै नमः श्रीभक्तानाम् अभयप्रदायै नमः श्री इष्टार्धदायिन्ये नमः श्रीघोराय नमः श्रीमहाघोराय नमः श्रीमहामायायै नमः श्रीवार्ताल्ये नमः श्रीजगदीश्वर्ये नमः श्री अन्धे अन्धिन्ये नमः श्रीरुन्धे रुन्धिन्यै नमः श्रीजम्भे जम्भिन्ये नमः श्रीमोहे मोहिन्यै नमः श्रीस्तम्भे स्तम्भिन्ये नमः श्रीदेवेश्यै नमः श्रीशत्रुनाशिन्ये नमः श्री अष्टभुजाय नमः श्रीचतुर्हस्तायै नमः श्री उन्मत्तभैरवाङ्कस्थाय नमः श्रीकपिललोचनाय नमः श्रीपञ्चम्ये नमः श्रीलोकेश्ये नमः श्रीनीलमणिप्रभायै नमः श्री अञ्जनाद्रिप्रतीकाशायै नमः श्रीसिंहारुढाय नमः श्रीत्रिलोचनाय नमः श्रीश्यामलायै नमः श्रीपरमायै नमः श्री ईशान्यै नमः श्रीनीलायै नमः श्री इन्दीवरसन्निभायै नमः श्रीघनस्तनसमोपेताय नमः श्रीकपिलायै नमः श्रीकलात्मिकायै नमः श्री अम्बिकायै नमः श्रीजगद्धारिण्यै नमः श्रीभक्तोपद्रवनाशिन्यै नमः श्रीसगुणायै नमः श्रीनिष्कलायै नमः श्रीविद्यायै नमः श्रीनित्यायै नमः श्रीविश्ववशङ्कर्यै नमः श्रीमहारूपाय नमः श्रीमहेश्वर्यै नमः श्रीमहेन्द्रितायै नमः श्रीविश्वव्यापिण्यै नमः श्रीदेव्यै नमः श्रीपशूनाम् अभयङ्कर्यै नमः श्रीकालिकायै नमः श्रीभयदायै नमः श्रीबलिमांसमहाप्रियायै नमः श्रीजयभैरव्यै नमः श्रीकृष्णाय नमः श्रीपरमेश्वरवल्लभायै नमः श्रीसुधायै नमः श्रीस्तुत्यै नमः श्रीसुरेशान्यै नमः श्रीब्रह्मादिवरदायिन्यै नमः श्रीस्वरूपिण्यै नमः श्रीसुराणाम् अभयप्रदाय नमः श्रीवराहदेहसम्भूतायै नमः श्रीश्रोणीवारालसे नमः श्रीक्रोधिन्यै नमः श्रीनीलास्याय नमः श्रीशुभदायै नमः श्री अशुभवारिण्यै नमः श्रीशत्रूणां वाक्स्तम्भनकारिण्यै नमः श्रीशत्रूणां गतिस्तम्भनकारिण्यै नमः श्रीशत्रूणां मतिस्तम्भनकारिण्यै नमः श्रीशत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः श्रीशत्रूणां मुखस्तम्भिन्यै नमः श्रीशत्रूणां जिह्वास्तम्भिन्यै नमः श्रीशत्रूणां निग्रहकारिण्यै नमः श्रीशिष्टानुग्रहकारिण्यै नमः श्री सर्वशत्रुक्षयङ्कर्यै नमः श्रीसर्वशत्रुसाधनकारिण्यै नमः श्रीसर्वशत्रुविद्वेषणकारिण्यै नमः श्रीभैरवीप्रियायै नमः श्रीमन्त्रात्मिकायै नमः श्रीयन्त्ररूपायै नमः श्रीतन्त्ररूपिण्यै नमः श्रीपीठात्मिकायै नमः श्रीदेवदेव्यै नमः श्रीश्रेयस्कर्यै नमः श्रीचिन्तितार्थप्रदायिन्यै नमः श्रीभक्तालक्ष्मीविनाशिन्यै नमः श्रीसम्पत्प्रदायै नमः श्रीसौख्यकारिण्यै नमः श्रीबाहुवाराह्यै नमः श्रीस्वप्नवाराह्यै नमः श्रीभगवत्यै नमः श्रीईश्वर्यै नमः श्रीसर्वाराध्यायै नमः श्री नमः श्री नमः श्रीमहिषासनायै नमः श्रीबृहद्वाराह्यै नमः इति श्री वाराही अष्टोत्तरशतनामावलिसम्पूर्णम्